हरि ओम। नमो नमः। सुप्रभातम। भवतां सर्वेषां स्वागतम्। अनुवर्तयामः। मङ्गलश्लोकेन आरम्भः। ॐ ब्रह्मा रुद्रकुमारः हरिवर्णयमाः वह्निरिन्द्रकुबेरः चन्द्रादित्यौ सरस्वत्युदधियुगनगाः वायुर्विभुजङ्गाः सिद्धा नद्योऽश्विनौ श्रीः दितिरदितिसुताः मातरश्चण्डिकाद्याः वेदास्तीर्थानि यज्ञाः गणवसुमुनयः पान्तु नित्यं ग्रहाश्च मनवे वाचस्पतये शुक्राय पराशराय ससुताय चाणक्याय च विदुषे नमोऽस्तु नयशास्त्रकर्तृभ्यः सकलार्थशास्त्रसारं जगति समालोक्य विष्णुशर्मेदं तन्त्रैः 5 सुमनोहरं शास्त्रम्। तर्हि वयं दृष्टवन्तः गतवर्गे देहि मे प्रभूतं धनम् इति अभीष्टः वरः कश्चित् प्रार्थ्यताम् इति प्रश्ने सौमिलकः आह तर्हि यदि एवं तत् देहि मे प्रभूतं धनम् इति वयं श्रुतवन्तः। ततः सः पुरुषः आह भोः किं करिष्यसि भोगरहितेन धनेन यतोहि तव भोजनाच्छादनाभ्यधिका प्राप्तिः नास्ति। भोजनाच्छादनाभ्यधिकं धनं नास्ति। तथा वदति सौमिलकः यद्यपि तस्य धनस्य भोगः नास्ति तथापि तत् धनं भवतु। तथापि देहि मे तत् प्रभूतं धनम् इति पुनः वदति। किमर्थं? कृपणः अपि अकुलीनः अपि, अकुलीनः इत्युक्ते कुलहीनः, सज्जनैः वर्जितः यः भवति सदा, तथापि सः नरः सेव्यते लोके यस्य स्यात् वित्तसञ्चयः। धन अस्ति चेत् समीपे आदरणीयः भवति। अतः धनं ददातु इति वदति। धनस्य भोगो नास्ति चेत् अपि धनमस्ति चेत् आदरणीयः भवति, अतः ददातु इति। पुनः सौमिलकः वदति शिथिलौ च सुबद्धौ च पततो न वा निरीक्षितौ मया भद्रे 10 वर्षाणि 5 च इति एकं प्रसिद्धं श्लोकं वदति। पुरुषः वदति किमेतत्, किं वक्तुमनाः त्वम् इति पृच्छति। सः अब्रवीत्, सौमिलकः अब्रवीत्, इदानीं कथा आरभ्यते अत्र। किं तत् शिथिलौ, किं तत् सुबद्धौ इति। शिथिलम् इत्युक्ते यत्र, उदाहरणं वदामि, फलं भवति, फलं वृक्षे भवति, वृक्षस्य फलस्य यदा सम्पूर्णतया रसं तत्र भवति तदा किं भवति, फलस्य किञ्चित् भारं भवति, तेन वृक्षात् पतति फलं किल। यथा कदाचित् आम्रवृक्षात् आम्रफलं पतति, द्राक्षफलमपि पतति। तदा किं भवति, पतनात् पूर्वं बहु दृढं भवति, तत्र बन्धनं, वृक्षात् बन्धनं दृढं भवति। यदा अतीव पक्वं भवति फलं तदा किं भवति, शिथिलं भवति किल, बन्धनं। जानन्ति भवन्तः सर्वे। तथा बन्धनं दृढं भवति, शिथिलं भवति इति अस्ति। तथैव अत्र शृगालकथा अस्ति। कथायाः नाम अस्ति, अत्र पश्यन्तु, वृषभ वृषणौ अनुसारि शृगालकथा। वृषभ वृषण अनुसारि शृगालकथा। वृषभ इत्युक्ते भवन्तः जानन्ति, परन्तु वृषण इत्युक्ते केचन न जानन्ति। वृषभ वृषण इत्युक्ते तत्र किं भवति, मूत्रपिण्डं भवति किल, मूत्रपिण्डस्य स्थानमस्ति तत्, नाम जेनिटल्स् इति भवति किल, वृषणम् इति तत्। तत्र वृषभस्य किं भवति, वृषणद्वयं दृश्यते शृगालेन, शृगाली भवति। तदेव किञ्चित् हास्यकरमपि अस्ति, किञ्चित् विषादमपि अस्ति, किञ्चित्
क्रोधभावम् अस्ति, बहु सम्यक् बहु अस्ति तत्र, इत्युक्ते भावं बहु अस्ति, अहं सम्पूर्णतया न जानामि, भवन्तः एतत् श्रुत्वा जानन्तु भवन्तः एव। तर्हि अग्रे कथा आरभ्यते अत्र। आम्, अत्र किमस्ति कथायाः विस्तरणम्? अस्तु, कथा इतः आरभ्यते। कस्मिंश्चित् अधिष्ठाने, कस्मिंश्चित् स्थाने अधिष्ठाने तीक्ष्णविषणः नाम महावृषभः वसति स्म। वृषभस्य नाम महावृषभः, सामान्यः न, वृषभस्य नाम अस्ति तीक्ष्णविषाणः। विषाणः भवन्तः जानन्ति, तत् शिरसि शिरसि भवति, यत् विषाणद्वयं भवति, तत् महावृषभः प्रतिवसति स्म। स च मदातिरेकात्, इत्युक्ते मदं भवति, अतिरेकात् परित्यक्त निजयूतः, इत्युक्ते निजम् इत्युक्ते स्वस्य स्वस्य समूहं परित्यक्त इतस्ततः गच्छन्, इत्युक्ते नियमपालनं न करोति, मदातिरेकात् नियमपालनं न करोति, एवं निजयूथात् परित्यक्तः भवति सः महावृषभः। इदानीं शृङ्गः इत्युक्ते विषाणः, शृङ्गः, शृङ्गाभ्यां किं करोति? क्रीडनं करोति, क्रीडां करोति। कथं? नदीतटानि विदारयन्। नदीतटे किं भवति? पुलिनं भवति, पुलिनराशि भवति। विदारयन् स्वेच्छया किं करोति? मकरसदृशानि षष्पाणि, इत्युक्ते बालतृण, बहु रुचिकरं भवति इति ते वदन्ति। तत्रापि षष्पाणि भवन्ति, धान्यानि भवन्ति तत्रापि। एवम् इत्युक्ते वित्तनानि भवन्ति तेषु एव, सस्येषु। एवं तानि भक्षयन्, रुचिकरं बहु भक्षयन् अरण्यचरः बभूव। अरण्ये चरति इति कारणात् अरण्यचरः अस्ति सः महावृषभः। अथ तत्रैव वने शृगालः भवति, शृगाली अपि भवति। शृगालस्य नाम अस्ति प्रलोभकः। तत्रैव वने प्रलोभकः नाम शृगालः प्रतिवसति स्म। स कदाचित् स्वभार्यया सह नदीतीरे सुखोपविष्टः तिष्ठति। सुखोपविष्टः आसते, तिष्ठति तत्र। यदा नदीतीरे सुखेन उपविष्टः भवति सः शृगालः, तदा भार्या किं वदति इति अग्रे पुनः एकं सुभाषितमस्ति। अत्रान्तरे सः तीक्ष्णविषाणः किं करोति? महावृषभः जलार्थं तदेव पुलिनम् अवतीर्णः। पुलिनम् इत्युक्ते नदीतटं यत्र स्याण्ड् भवति, समुद्रतटे अपि स्याण्ड् भवति खलु, पुलिनराशि इत्युक्ते स्याण्ड्। पुलिनम् अवतीर्णः। ततश्च तस्य लम्बमानौ वृषणौ अवलोक्य, ततश्च तस्य वृषभस्य लम्बमानौ वृषणौ अवलोक्य, तत्र शृगाल्या इत्युक्ते शृगाली भवति, शृगाली भार्या भवति, भार्यया शृगाल्या शृगालः अभिहितः, भार्यया शृगालः उक्तः। शृगाली किं वदति? शृगालं तत्र शृगाली किं करोति? लम्बमानौ वृषणद्वयम् अवलोक्य शृगाल्या शृगालः अभिहितः किं वदति? स्वामिन् पश्य अस्य वृषभस्य मांसपिण्डौ लम्बमानौ यथा स्थितौ, अत्र अग्रे स्पष्टं स्थितौ, तदेतौ क्षणेन प्रहरेण वा पतिष्यतः। क्षणेन इत्युक्ते कालं, क्षणकालम् इति।
प्रहरेण अपि इत्युक्ते निमिषेण इति अपि अर्थः अस्ति। अत्र भाष्येषु तत्रापि अर्थः अस्ति। अत्र भाष्यमपि पठामः इदानीं किञ्चित्। आम्, आ, वित्तसञ्चयः इत्युक्ते धनसञ्चयः, शिथिलौ इत्युक्ते श्लथौ, सुवृद्धौ इत्युक्ते वृद्धिप्राप्तौ तौ, पततः पतिष्यतः न वा अथवा न पशितः वा इति निरीक्षितौ विलोकितौ इति एकम्। पुनः वृषभ अनुग शृगालकथा इति अस्ति। अत्रैव अधिष्ठाने इत्युक्ते नगरे, स्थाने नगरे, महावृषभः इत्युक्ते बलीवर्धः, बलीवर्धः मदातिरेकात् इत्युक्ते मदम् आधिक्यम् यत्र भवति मदाधिक्यात्, परित्यक्तनिजयूतः इत्युक्ते त्यक्तनिजसमूहः, विदारयन् इत्युक्ते विघटयन्, मरकस्तसदृशानि इत्युक्ते मरकतमणिसदृशानि इत्युक्ते हरितवर्ण मरक मणिसदृशानि, बालतृणानि, हरितवर्णानि, षष्पाणि, घासाङ्कुराणि इत्युक्ते तृण अङ्कुराणि अपि भवन्ति, तृणानि भवन्ति, तृणानाम् अङ्कुराः अपि भवन्ति, तत्रैव धान्यं भवति, षष्पं भवति इति। अरण्यचरः वनगः इति अपि अत्र अत्र पदानां ज्ञानं भवति। जलार्थं जलपानार्थं पुलिनं नदीतटं यत्र पुलिनराशिः भवति, वृषणौ अण्डकोशौ, अण्डकोशौ मूत्रपिण्डस्थाने तस्य अण्डकोशं द्वयं भवति, तत् क्षणेन इत्युक्ते मुहूर्तेन इति कालसदृशं, पुनः प्रहरेण इत्युक्ते किञ्चित् अधिकं निमिषेन वा इति। पृष्ठानुगायिना इत्युक्ते पृष्ठम् यत्र अनुसरणं भवति तत्र। तर्हि पतिष्यतः इत्युक्ते द्वौ मांसपिण्डौ लम्बमानौ, यथा वृक्षात् फलद्वयं पतति तथा पततः वा न पततः वा इति ते तौ द्वौ, शृगालः शृगाली, अवलोक्य वृषणौ एवं चिन्तयतः, एतौ क्षणेन वा प्रहरेण वा पतिष्यतः इति शृगाली वदति शृगालम्। एवं ज्ञात्वा भवता इत्युक्ते शृगालेन, भवता इत्युक्ते शृगालेन पृष्ठानुयायिना भाव्यम्। इदानीं वृषभस्य पृष्ठे अनुसरतु इति वदति भार्या। शृगाली वदति शृगालम्, इदानीं वृषभस्य पृष्ठे अनुसरणं करोतु, अनुगच्छतु इति वदति। तदा शृगालः किं वदति, प्रिये न ज्ञायते कदाचित् एतयोः पतनं भविष्यति न वा, भविष्यति वा न वा, कदाचित् एतयोः पतनं भविष्यति इति न ज्ञायते इति शृगालः वदति। अवगतं किल? इत्युक्ते तत् तस्मात् कारणात् किं वृथा श्रमाय मां नियोजयसि, एतत् वृथा श्रमः, तस्मै मां किमर्थं नियोजयसि इति पृच्छति शृगालः। तत् किं वृथाश्रमाय, तस्मै वृथाश्रमाय किं मां नियोजयसि इति पृच्छति शृगालः। अत्रस्थः तावत् जलार्थम् आगतान्, अत्रस्थ इत्युक्ते अत्र स्थित्वा, अत्रस्थः तावत् जलार्थम् आगतान्, इदानीं नदी तटं भवति, तत्र जलार्थम् आगतान् मूषकान् भक्षयिष्यामि त्वया समं। त्वया समम् इत्युक्ते त्वया सह, अत्रस्थः, भक्षयिष्यामि इत्युक्ते अहं कथम्, अत्रस्थः इत्युक्ते अत्र स्थित्वा, तावत् जलार्थम् आगतान् मूषकान् भक्षयिष्यामि त्वया समम् इति वदति। मार्गः, अयं मार्गः, एषः मार्गः, यतः तेषां मूषकानां मार्गः अस्ति, आवां मार्गे स्थित्वा सम्यक् अत्र आनन्दं प्राप्नुमः, प्रभूतम् अत्र भोजनम् अस्ति किल,
नदीतटे इति वदति शृगालः। अपरम् अन्यच्च, अपरम् इत्युक्ते अन्यच्च, यदि त्वां मुक्त्वा त्वां मुक्त्वा अस्य तीक्ष्णविषाणस्य वृषभस्य पृष्ठे गमिष्यामि चेत्, यदि तथा करोमि चेत्, अत्र पुनः अन्यत् कारणं वदति, किमर्थं न गन्तव्यम् इति अन्यत् कारणं वदति। अपरं यदि त्वां मुक्त्वा अस्य तीक्ष्णविषाणस्य वृषभस्य पृष्ठे यदि गमिष्यामि, तद् आगत्य अन्यः कश्चित् एतत् स्थानं समाश्रयिष्यति। इत्युक्ते स्थानम् आक्रमणं कृत्वा अत्र अन्यः मृगः वा कश्चित्, अन्यः शृगालः वा कश्चित्, यत्र स्थानम् अन्यः समाश्रयिष्यति तदा पुनः अस्माकम् आगमनं कष्टं भवति किल। तदेव वने तदेव किल, स्थानं स्थानाक्रमणं तत् भवति किल, मनुष्याणामपि भवति, जन्तूनामपि भवति। एवं कारणद्वयं वदति किमर्थं न गन्तव्यं, पृष्ठे, वृषभस्य पृष्ठे किमर्थं न गच्छामि इति वदति। तदा शृगाले किं भवति इति पश्यामि। कश्चित् एतत् स्थानं समाश्रयिष्यति इति वदति। नैतत् युज्यते कर्तुं, न युक्तम् एतत् कर्तुं न युज्यते इति उक्तम्। अत्र एवं पदानां ज्ञानं वयं प्राप्नुमः। एतयोः मांसपिण्डयोः वृथाश्रमाय व्यर्थक्लेशाय, व्यर्थक्लेशः एतत् सर्वं, त्वया सार्धं, त्वया समं, त्वया सह, मुक्त्वा इत्युक्ते विहाय, एतत् स्थानं मुक्त्वा इत्युक्ते समाश्रयिष्यति इत्युक्ते आश्रयिष्यति, तत्र आगमिष्यन्ति। पुनः अत्र पश्यन्तु, ध्रुवाणि इत्युक्ते निश्चितानि, अध्रुवाणि इत्युक्ते अनिश्चितानि, निषेवते इत्युक्ते समाश्रयति, अग्रे अस्ति तत् एतत् सर्वं पश्यामः। नैतत् युज्यते कर्तुं, यः ध्रुवाणि परित्यज्य इत्युक्ते निश्चितानि भोजनानि वा वस्तूनि वा ध्रुवाणि परित्यज्य अध्रुवाणि निषेवते, इत्युक्ते यत् शाश्वतमस्ति तत् त्यक्त्वा यत् अशाश्वतमस्ति तस्य पृष्ठतः अनुगच्छामि इति यः चिन्तयति, तथा किं भवति, ध्रुवाणि तस्य नश्यन्ति, अध्रुवं तु पूर्वमेव नष्टमस्ति। अध्रुवं तु अशाश्वतं तु कदापि तत्र नासतो भावः अभावः विद्यते सतः इति भवति किल, नासतो भावः इति श्लोकमपि अस्ति। एवम् अध्रुवं तु नष्टमेव पूर्वं, ध्रुवाणि तु तस्य नश्यन्ति, अतः न गन्तव्यम् इति शृगालः वदति शृगालीं। यः ध्रुवाणि परित्यज्य अध्रुवाणि निषेवते, ध्रुवाणि तस्य नश्यन्ति, अध्रुवं तु नष्टमेव च इति वदति। शृगाली किं वदति पश्यतु, यदा यदा शृगालः न गन्तव्यम् इति वदति, शृगाली गच्छतु इति वदति, तदा शृगाली आह, शृगाली किं वदति पश्यन्तु, भोः का पुरुषः त्वम् इति वदति। इत्युक्ते पौरुषमेव नास्ति कार्ये इति वदति। कथं न गच्छामि इति वदति भवान् इति किञ्चित् उपालम्बं, निन्दावाक्यम् इति आरम्भं करोति। का पुरुष इत्युक्ते यथा क्लैब्यं मास्म पार्थ इति वदति, नपुंसकः इति, इत्युक्ते कार्ये प्रयत्नशीलः न, आलस्य कार्यं त्यक्त्वा यथा आलसः भवति, इत्युक्ते अधमपुरुषः यथा भवति तथा। कुनदिका इत्युक्ते क्षुद्रसरित्, सुपूरा इत्युक्ते पूरयितुं शक्या। एवम् अत्र वदति, शृगाले वदति, का पुरुषः त्वं, यत् किञ्चित् प्राप्तं तेनापि सन्तोषं करोषि इति करोति। यत् किञ्चित् प्राप्तं तेनापि सन्तोषं करोषि इति निन्दां करोति। यथा सुपूरा स्यात् कुनदिका, सुपूरः मूषिकाञ्जलिः, सुसन्तुष्टः कापुरुषः स्वल्पकेनापि तुष्यति इति वदति। इदानीं कापुरुषः किं करोति, अधिकं प्रयत्नशीलः न भवति, किञ्चित् स्वल्पेन सन्तुष्टः भवति।
तथैव मूषिकस्य अञ्जलिः अपि सुपूरः पूर्णं भवति चेत् तत्र सन्तुष्टः भवति, इत्युक्ते स्वल्पकेनैव सन्तुष्टः भवति। कुन् अधिका इत्युक्ते लघु लघु नदिका नदी नदी भवति। कुन् अधिका इत्युक्ते वदन्तु। तत्रापि किञ्चित् जलं प्राप्नोति चेत् सन्तुष्टा भवति सा नदी इति अर्थः अस्ति। एवं तस्मात् पुरुषेण सदा एव उत्साहवता भाव्यम्। कापुरुषस्य उत्साहः न भवति इति, तस्मात् पुरुषेण सदैव उत्साहवता भाव्यम्। अत्रापि नदीतटद्वयमिव विरुद्धभावं स्थापयति एषः ग्रन्थकर्ता। उक्तं च यत्र उत्साहसमारम्भः। इदानीं शृगालः अपि सम्यक् वदति, शृगाली अपि सम्यक् भवति सुभाषितानि। उभयत्रापि अस्माकं ज्ञानं भवति। इदानीं ज्ञानयोः मन्थनं भवति अत्र। यत्र उत्साहसमारम्भः भवति, यत्र आलस्यविहीनता भवति, नयविक्रमसंयोगः, तत्र श्रीः अचला ध्रुवम्। धनप्राप्ति कुत्र भवति? श्रीः ध्रुवम्। अचला कुत्र भवति? श्रीः निश्चयं कुत्र भवति चेत्, यथा अस्माकं नीतिज्ञानं भवति। नीतिशास्त्रपठनेन अस्माकं पर्यवसानज्ञानं, किं ध्रुवं किम् अध्रुवं, किं कर्तव्यं किं न कर्तव्यम् इति, तेन ज्ञानेन विक्रमसम्पन्नाः वयं भवामः किल। तदेव अत्र आशयः पञ्चतन्त्रपठनस्य। नयविक्रमसंयोगः एव तत्र वयं भवामः सर्वे। नयविक्रमसंयोगः, तत्र श्रीः धनम् अचलं भवति, श्रीः अचला ध्रुवं भवति। यत्र उत्साहसमारम्भः, उत्साहेन समारम्भः भवति कार्येषु, यत्र आलस्यविहीनता भवति। एतत् सर्वं सत्यमस्ति एतत्। अतः एव नीतिशास्त्रं महाभारते अपि विदुर यत् वदति तत्रापि ज्ञानं भवति, धृतराष्ट्र यत् वदति तत्रापि ज्ञानं भवति, दुर्योधन यत् वदति तत्रापि ज्ञानं स्थापयति व्यासः। तथैव अत्र सर्वेषु अपि ज्ञानं, सर्वेषु श्लोकेषु अपि ज्ञानं स्थापयति ग्रन्थकर्ता। अग्रे तद् दैवमिति सञ्चित्य, दैवम् इत्युक्ते लक् इति सञ्चित्य, त्यजेत् न उद्योगम् आत्मनः। त्यजेत् त्यजेत् न उद्योगम् आत्मनः, अनुयोगं विना तैलं तिलानां नोपजायते इति वदति। अनुयोगं विना तैलं, सेसमी सीड्, सेसमी आयल्स् कथं भवति भवन्तः जानन्ति किल। सेसमी आयल् मर्दनेन भवति किल, तिलानां मर्दनेन भवति किल। इदानीं सर्वं दैवमिति चिन्त्य न त्यजेत् किल। सर्वं दैवम्, एव्रिथिङ्ग् इस् लक् इति उक्त्वा प्रयत्नं यः त्यजति तत्र दोषः भवति इस् द थिङ्ग् हियर्। दट् इस् द एसेन्स् आफ् दिस् नीतिशास्त्रम्। तद् दैवमिति सञ्चित्य न त्यजेत् उद्योगम् आत्मनः। आत्मनः प्रयत्नः न त्यक्तव्यः। केन चिन्तनेन? तत्सर्वं दैवम् इति सञ्चित्य न त्यजेत् उद्योगम् आत्मनः। किमर्थं चेत् तैलमपि तिलानां कथं भवति? मर्दनेन, अनुयोगं विना तैलं न भवति किल, न उपजायते, न सम्भवति। उपजायते इत्युक्ते सम्भवति, तैलमपि न सम्भवति तिलानाम्। एवं अनुयोगं विना इत्युक्ते प्रयत्नेन विना, तिलानां मर्दनेन विना तैलं न भवति किल। अतः कापुरुषः मा भवतु, प्रयत्नेन अग्रे कार्यं करोतु इति शृगाली वदति सर्वदा। तथा अन्यच्च यः, पुनः अन्यत् अपि कारणं भवति, कारणानि अत्र। यः स्तोकेन अपि सन्तोषं कुरुते मन्ददीः, सुधीः न, पण्डितः न, ज्ञानी न, मन्ददी, अधमः इति।
जनः स्तोकेन अपि सन्तोषं कुरुते यः तस्य भाग्यविहीनस्य दत्ताश्री अपि मार्ज्यते. Whatever the money he gets will be wiped out. Marjate, very nice word. दत्ताश्रीपि मार्जते भाग्यविहीनस्य कस्य यस्तोकेन अपि सन्तोषं कुरुते मन्ददिः जनः तस्य भाग्यविहीनस्य एतत् सर्वं नीतिशास्त्रे सन्ति परन्तु तत् उपयुज्य इदानीं शृगालं निन्दति एषः भत्स्यति अपि. यः स्तोकेन अपि सन्तोषं कुरुते मन्ददिः जनः तस्य तस्य तादृश भाग्यविहीनस्य श्रीः दत्ता अपि शीघ्रमेव मार्ज्यते. इत्युक्ते न तिष्ठति, धनमपि न तिष्ठति. यच्च त्वं वदसि एतौ, इदानीं त्वं वदसि एतौ पतिष्यत वा न वा, तदपि अयुक्तं, तदपि न युक्तम्. उक्तं च कृतनिश्चयिनः वन्द्या, इत्युक्ते वन्दनार्हाः, वन्दनं तुङ्गिमा न प्रशस्यते इति वदति. इत्युक्ते कृतनिश्चयः इत्युक्ते स्थिरनिश्चयः येषां भवति ते स्थिरनिश्चयः, येषां भवति ते कृतनिश्चयिनः, कृतनिश्चयी कृतनिश्चयिनः ते किम् इत्युक्ते ते पूज्याः, ते वन्द्याः. किमर्थं चेत् अत्र कार्यशूरता यस्य नास्ति सः तुङ्गिमाः इति अत्र अस्ति. तुङ्गिमाः न प्रशस्यते इति अत्र टैपो अस्ति, न प्रशस्यते इति एव अस्ति. अत्रापि दर्शयामि भवतां. स्वल्पकेन तुष्यति इति अस्ति. अत्रापि पश्यन्तु. उत्साहवता सोहोत्साहेन भाव्यं भवितव्यम्. उत्साहसमारम्भः उत्साहेन कार्य आरम्भः भवति. आलस्यविहीनता दीर्घसूत्रता च न भवति. नयविक्रमसंयोगः नीतेः पुरुषार्थस्य च मेलनं भवति. यत्र उभयोः नीतिज्ञानेन अपि विक्रमसम्पन्नेन अपि. श्रीः इत्युक्ते धनं लक्ष्मीः अचला निश्चला भवति इति ध्रुवं. दैवं भाग्यं सञ्चित्य विचार्य दैवेन देयम् इति निश्चित्य आत्मनः स्वस्य उद्योगः न त्यजेत्. अनुयोगं विना उद्यमेन विना तैलमपि न सम्भवति इति एतावत् अत्रापि पश्यामः. अयुक्तम् इत्युक्ते अनुचितं. कृतनिश्चयिनः दृढनिश्चयिनः जनाः वन्द्याः इत्युक्ते पूज्याः मान्याः गौरवनीयाः. तुङ्गिमाः इत्युक्ते स्थूलाः आलस्यजनाः ये अग्रे कार्यं कर्तुम् अग्रे न गच्छन्ति ते इति अर्थः. न प्रशस्यते न प्रशंसार्हः न भवन्ति इति वदति. एवं कृतनिश्चयिनः एव पूज्याः भवन्ति. तुङ्गिमाः न प्रशस्यते इति अस्ति. यतः चातकः एतत् चातकः कः वराकः अयं यस्य इन्द्रः वारिवाहकः इति अस्ति. अत्रापि पाण्डित्यं श्लोकरचनेन पाण्डित्यमपि अत्र अस्ति. चातकः इत्युक्ते पक्षी. चातकः इत्युक्ते पक्षी अस्ति. सः किं करोति? ऊर्ध्वं वर्षस्य जलबिन्दुं प्राप्य तदपि कस्मिंश्चित् काले एव प्राप्नोति किल. चातकः निरीक्षणं करोति, बहु निरीक्षणं करोति प्रयत्नेन. तस्य प्रयत्नं पश्यतु. चातकः वराकः दीनेन आकाशं पश्यति. वराकः इत्युक्ते दीनः. कः वराकः? आर्डिनरी इति अपि अस्ति वराकः इत्युक्ते. अयं प्रयत्नेन किं करोति? इन्द्रः अपि तस्य ददाति. किं ददाति? जलं ददाति. तस्य मुखे जलबिन्दुं पातयति किल इन्द्रः. इन्द्रः कः? वारिवाहकः इत्युक्ते मेघं वाहयति किल. कथं वाहयति?
वारि इत्युक्ते जलं, जलं कथं प्रापयति अस्माकं सर्वेषां, मेघेन किल। अतः इन्द्रस्य विशेषणपदमस्ति तत् जलवाहकः इति। इन्द्रः जलवाहकः, वराकः इत्युक्ते अत्र दीनः। अत्र अ, पदानां अत्र सौन्दर्यमस्ति। वराकः वारिवाहकः यस्य इन्द्रः एव इति अस्ति। चातकः कः वराकः, अयं यस्य अयं चातकः दीनः पूर् चातकः इति अर्थः। यस्य इन्द्रः एव वारिवाहकः इत्युक्ते कृतनिश्चयः भवति चातकः। शी डजन्ट गिव अप, दैट बर्ड डजन्ट गिव अप, ही डजन्ट गिव अप। सो why one should not give up is what Shrigali vadat, Shrigalam. Tasya ordinary chataka is not giving up. Why are you giving up iti tatra nindam karoti Shrigalam. Aparam मूषक मांसस्य खादित्वा खादित्वा I am so bored iti api vadati Shrigali. Nirvinnaham. This is the word to be used when you do repeated things and you get bored. This is the That's why this Panchadantram has lot of expressions. Bhav Prakatanam Bhavu Asti Atra. Aparam Mushaka Mamsasya Kadanena Nirvinna Aham iti vadati. Nirvinnaha Pumlinga Rupam, Nirvinna Silinga Rupam, Shurgaliva. Etau cha Mamsapindau पतनप्रायौ इत्युक्ते प्रायेण पतति, इदानीं वा क्षणेन वा इति प्रायौ, पतनप्रायौ, है प्राबबिलिटी, प्रायः इत्युक्ते प्राबबिलिटी, पतनप्रायौ दृश्येते, तथा दृश्येते वने फलमपि फलद्वयमपि वृक्षात् पतनप्रायौ दृश्यते किल, बहु वयं दृष्टवन्तः। अतः तौ तथा चिन्तयतः, मांसपिण्डौ अपि पतनप्रायौ इति चिन्तयतः, दृश्येते। तत् सर्वथा कर्तव्यम. You have to do it. There is no other way. That's what Shrugali says. Sarvata kartavyam na anyatha iti vadati Shrugali. Shrugalam vadati, bhartaram vadati. Atha eshaha tad akarnya. इत्युक्ते Shrugali vachanam shrutva. एषः शृगालः तद् आकर्ण्य मूषकप्राप्तिस्थानं परित्यज्य किं करोति शृगालः, तीक्ष्णविषाणस्य पृष्ठम् अनुगच्छति। तीक्ष्णविषाणस्य महावृषभस्य पृष्ठम् अन्वगच्छत्, अनुगच्छति लङ्लकारः, अन्वगच्छत्, अनु प्लस् अगच्छत्। अथवा साधु इदमुच्यते, साधु इदमुच्यते तावत् स्यात् सर्वकृत्येषु पुरुषः अत्र स्वयं प्रभुः। कियत् पर्यन्तं पुरुषः स्वस्य कृत्येषु स्वयं प्रभुः भवति, यावत् स्त्रीवाक्य अंकुश विक्षुण्णः यावत् न ध्रियते बलात्, तावत् पर्यन्तं पुरुषः स्वयं प्रभुः भवति। यथा स्त्रीवाक्य अंकुश, अंकुश इत्युक्ते तत् बहु शार्प् भवति। अंकुशं गजवाहनं समये भवति किल, तत् अंकुशम्। अंकुशेन यदा यदा अंकुशेन यदा विक्षुण्णः इत्युक्ते स्टाब्ड् वत्, अंकुशेन विक्षुण्णः भवति इत्युक्ते विद्धः, विद्धः भवति। अंकुशेन विद्धः विक्षुण्णः भवति, बलात् न ध्रियते, यावन्न बलात् ध्रियते इत्युक्ते स्वयं प्रभुः भवति। अत्र पश्यन्तु, वराकः इति श्रुतवन्तः। निर्विण्णा इत्युक्ते खिन्ना, अन्यथा अन्यप्रकारेण सर्वकृत्येषु सर्वकार्येषु प्रभुः स्वामी भवति, विधायकः भवति। श्रीवाक्य अंकुश विक्षुण्णः इत्युक्ते श्रीवचन अंकुशेन नियन्त्रितः भवति, यावत् न ह्रियते न निगृह्यते इति अस्ति। न
न ह्रियते इत्युक्ते न निगृह्यते इति अस्ति अर्थः। अत्र यावत् न ह्रियते इति अस्ति, उद् उत् ह्रियते इत्यपि भवितुमर्हति। नावत् उद्ध्रियते बलात् इत्युक्ते बलात् हरति। शृगाली शृगालं हरति इति। ह्रियते इत्युक्ते हरति। उद्ध्रियते हलति। यावत् न उद्ध्रियते एवं न ह्रियते बलात् तावत् पर्यन्तं पुरुषः सर्वदा स्वयं प्रभु भवति सर्वकृत्येषु स्वकार्येषु अपि इति एवं भवति। एतत् बहु वचनानि भवन्ति सुभाषितेषु, एतदपि एकम्। इदानीं यथा शृणोति तादृशवाक्यं, ते सर्वे न कुर्वन्ति तथा, क्वचित् तथा भवति इति अर्थः। यथा यत्र तत् भवति एवं, तदा किं भवति चेत् तत्र अकृत्यं मन्यते कृत्यम्। यथा तत्र शृणोति तादृशवचनं शृणोति, तत् तदा किं भवति, अकृत्यमपि मन्यते कृत्यं। यत् अकर्तव्यं भवति तथापि मन्यते, हा इदानीं कर्तव्यमेव इति मन्यते। तत् आश्चर्यमस्ति लोके अपि। यत्र न गन्तव्यं तत्र गच्छति। अगम्यमपि मन्यते सुगम। सुगम इत्युक्ते गमनार्हः स्थानम् एव इति, गमनार्हं स्थानमेव मन्यते तथा। अभक्ष्यमपि मन्यते भक्ष्यं। यत् न भक्षणीयमपि तदपि भक्षणीयमेव भवति। कस्य कः मन्यते एतत् सर्वं? नरः मन्यते एतत् सर्वं। नरः अकृत्यमपि मन्यते कर्तव्यं। कीदृशः नरः? स्त्रीवाक्यप्रेरितः, स्त्रीवाक्य अंकुशेन विद्धः विक्षुण्णः नरः तथा मन्यते इति एकः। एवं सः तस्य इत्युक्ते वृषभस्य, महावृषभस्य पृष्ठतः स भार्यः इत्युक्ते भार्यया सह परिभ्रमन्, परिभ्रमति वने। पतति वा न पतति वा, पततः वा न पततः वा इति द्वौ अपि परिभ्रमतः, परिभ्रमन् चिरकालम् अनयत्। बहुकालं नयति स्म। नयतः उभौ चिरकालम् अनयत्। न च कालान्तरमपि न च तयोः पतनम् अभवत्। तयोः मांसपिण्डयोः वृषणोः पतनम् अभवत् वा? न अभवत्। ततः च निर्वेदात्, निर्वेदात् इत्युक्ते दुःखकारणात्, वैराग्यकारणात्, निर्विण्णकारणात्, निर्विण्ण एतत् सर्वं निर्वेदात् इति एकम् अन्यत् पदमस्ति। निर्वेदात् 15 वर्षे, एवं 15 वर्षाणि कालं, तावत् कालपर्यन्तम् अनयत्, नयति 15 वर्षाणि वृषभस्य पृष्ठतः वर्षे। 15 वर्षे शृगालः किं वदति? स्वभार्याम् आह शृगालः शिथिलौ च सुबद्धौ च पततः पततो न वा निरीक्षितौ मया भद्रे 10 वर्षाणि 5 च अतीतानि इति वदति। तस्य तयोः तत् पश्चात् अपि पतः न भविष्यति इति वदति। तत् तदेव स्वस्थानं गच्छावः इति शृगालः वदति शृगालिम्। अतः अहं ब्रवीमि। अहम् इत्युक्ते कः? सोमिलकः। एतत् कथाम् उक्त्वा सोमिलकः इदानीं वदति शिथिलौ च सुबद्धौ च इति। पुरुषः इदानीं किं वदति? एतत् कथा, एतां कथां श्रुत्वा यदि एवं, तर्हि इदानीम् आम्, पूर्वं किं वदति सोमिलकः? देहि मे प्रभूतं धनम् इति वदति किल? देहि मे प्रभूतं धनम् इति वदति। पुनः कुत्र गतम्?
पूर्वं व्रीहिमे प्रभूतं धनम् इति उक्तं किल पूर्वम् अत्र उक्तं पुनः वदति सोमिलकः तथापि ददातु भोगरहितेन अपि भोजनाच्छादनकमिति इदानीम् एतत् उक्त्वा धनसञ्चयः वित्तसञ्चयः भवति चेत् आदरणीयः भवति इति उक्त्वा किमर्थं धनं दातव्यं मह्यम् इति शिथिलौ च सुबद्धौ च पततः पततो न वा निरीक्षितौ मया भद्रे 10 वर्षाणि पञ्च च इति कथां वदति किम् एतत् इत्युक्ते सोमिलकः एतां कथां वदति इदानीं भवन्तः सर्वे वदन्तु किमर्थम् एतां कथां वदति किञ्चित् अन्म्यूट् कृत्वा वदन्तु अनन्तरम् एषः धनं ददाति तस्मै परन्तु एतां कथां किमर्थं वदति इति भवन्तः जयन्तिलाल महोदय भवान् किञ्चित् सम्यक् उक्तवान् तत् अस्माकं वाट्साप् गणे पुनः तत् कृपया वदतु इदानीं सोमिलकः धनार्थं प्रयत्नं कृतवान् किन्तु धनं न आगतं कारणमासीत् तस्य भाग्ये न आसीत् धनं अतः सोमिलकः भाग्यदेवं वदति अहं तु प्रयत्नं कृतवान् किन्तु तत्र धनस्य मम भाग्ये धनं न अस्ति अतः धनम् अपगच्छति अतः भवान् एव मां धनं ददातु कारणमस्ति अहं यत् अशक्यम् अस्ति तस्य कृते प्रयत्नं कृतवान् किन्तु सफलता न आगता अतः भवान् एव मां ददातु अन्ये वदन्ति किमर्थम् एतां कथां निवेदयति सुमिलकः यथा विफलं कार्यं कुर्वन् आसीत् सः कः तत्र सुमिलकः तथा एव न तत्र शृगालः तथा एव सोमिलकः अपि विफलं प्रयत्नं बहुवर्षाणि कृतवान् इति तत्र आशयः स्यात् खलु सम्यक् सम्यक् उक्तम् अन्ये महोदय अत्र प्रयत्नस्य विशेषता स्थापयति किल शृगालः सो फलं भवतु वा न वा अहं पुनः पुनः प्रयत्नमेव कर्तुम् इच्छामि अतः धनं ददातु यत् मया सह तिष्ठति वा न वा इति मम चिन्ता नास्ति सो प्रयत्नं विफलं फलं चेदपि अहं पुनः पुनः कर्तुम् इच्छामि इति अहं चिन्तयामि सम्यक् सम्यक् उक्तम् एतत् बहु सम्यक् उक्तवन्तः भवन्तः अन्ये वक्तुम् इच्छन्ति वेरी नाइस् डिस्कशन् थैंक यू शिथिलौ च सुबद्धौ च पततः पततो न वा निरीक्षितौ मया भद्रे 10 वर्षाणि पञ्च च इति अतः अहं ब्रवीमि शिथिलौ च सुबद्धौ च पततः पततो न वा निरीक्षितो मया भद्रे 10 वर्षाणि पञ्च च इति इदानीं पुरुषः वदति अहो यदि एवं तत् गच्छ भूयोऽपि वर्धमानपुरम् इदानीं पुनः इदानीम् एषः वदति पुरुषः वदति भूयः अपि पुनः भूयते पुनः अनन्तमहोदय जानाति किं तत् पुरं गच्छति एषः इति वर्धमानपुरं तत्र द्वौ वणिक्पुत्रौ वसतः इदानीं पुरुषः वदति वर्धमानपुरे द्वौ वणिक्पुत्रौ वसतः एतदपि बहु सम्यक् अस्ति कथा एषा अपि अग्रे एकस्य वणिक्पुत्रस्य नाम अस्ति गुप्तधनः द्वितीयस्य वणिक्पुत्रस्य नाम अस्ति उपभुक्तधनः कृपया भवन्तः वदन्तु प्रथमस्य नाम किम् उच्चैः वदन्तु गुप्तधनः द्वितीयस्य नाम किम् उपभुक्तधनः गुप्तधनः इत्युक्ते धनरक्षणं गोपयति इति किल उपभुक्तधनः इत्युक्ते उपभुञ्जते यः धनस्य यः वदतु कृपया वदतु धनस्य व्ययं करोति सम्यक् तत्र आस्वादनं करोति धनस्य इति आमाम् उत्तमम् एवं गुप्तधनः
उपभुक्तधनः इति द्वौ वणिक्पुत्रौ वसतः वर्धमानपुरे इति पुरुषः एतत् वदति। बहु सम्यक् अस्ति एतत्। अत्रापि ज्ञानम् उद्भवति अस्मासु कथायाः पठनेन। ततः तयोः स्वरूपं बुद्ध्वा ज्ञात्वा एकस्य वरः प्रार्थनीयः। इदानीम् अभीष्टः वरः प्राप्नोति इति वदति किल, इदानीम् अग्रे तत् अनुसृत्य वदति, इदानीं धनं ददामि, परन्तु कस्य स्वरूपं धनं ददामि इति पृच्छति। इदानीम् एवं गत्वा तयोः मेलनं कृत्वा तयोः स्वरूपं ज्ञात्वा बुद्ध्वा इत्युक्ते ज्ञात्वा एकस्य वरः प्रार्थनीयः। इत्युक्ते गुप्तधनस्वरूपस्य वरः वा उपभुक्तधनस्य स्वरूपः वरः वा प्रार्थनीयः इति कार्यं ददाति। इदानीं यदि ते धनेन, यदि तव धनेन प्रयोजनम् अभक्षितेन, इदानीम् अत्रापि गुप्तधनः अभक्षितेन धनेन कार्यं करोति, प्रयोजनं तस्य भवति। अत्र उपभुक्तधनः अपि अभक्षितेन धनेन एव जीवनं करोति एषः अपि, उभौ अपि तथैव करोति। इत्युक्ते धनमस्ति, परन्तु धनेन ते अभक्षितेन, इत्युक्ते भोगं तस्य कथं भोगरहितेन धनेन कथं जीवनं करोति एषः गुप्तधनः, भोगरहितेन धनेन उपभुक्तधनः अपि कथं जीवनं करोति इति दृष्ट्वा इति अर्थः अस्ति। बहु सम्यक् अस्ति एतत्। स्वरूपं बुद्ध्वा एकस्य वरः प्रार्थनीयः इति वदति। यदि ते धनेन प्रयोजनम् अभक्षितेन अस्ति, ततः त्वामपि गुप्तधनं करोमि, अथवा दत्तभोग्येन धनेन ते प्रयोजनं भवति। इत्युक्ते उपभुक्तधनं किं करोति, यत् धनम् आगच्छति तत् दानं करोति, तत् स्वस्य अनुभवं न करोति। सः उपभुक्तधनः सर्वदा दानं एव करोति, ते अन्येषां ददाति सर्वदा। तत्रापि धन भोगरहितेन धनेन जीवनं करोति उपभुक्तधनः अपि, व्ययमेव करोति। यथा भव्या महोदय उक्तवती, व्ययमेव करोति, दानं तादृशमेव करोति। गुप्तधनः अपि भोगरहितेन धनेन जीवनं करोति। तत् कथम् इति अग्रे पश्यन्तु, आश्चर्यमस्ति एतदपि। अथवा दत्तभोग्येन धनेन ते प्रयोजनं तद् उपभुक्तधनं करोमि। इदानीं गुप्तधनं करोमि वा उपभुक्तधनं करोमि वा इति एकः वरः प्रार्थनीयः। गच्छतु वर्धमानपुरम् इति वदति पुरुषः। एतावत् स्पष्टं किल। एवम् उक्त्वा पुरुषः अदर्शनं गतः। अदर्शनं गतः इत्युक्ते अन्तर्धानं गतः, अन्तरधीयत इति अस्ति किल, अन्तर्धानं भवति, अन्तर्दधाति। एवमुक्त्वा अदर्शनं गतः। सोमिलकः अपि विस्मितमनाः, आश्चर्यं प्राप्य विस्मितमनाः भूयः अपि पुनः अपि कुत्र गतः, वर्धमानपुरं गतः, पुनः वर्धमानपुरं गतः। अथ सन्ध्यासमये गत्वा श्रान्तः कथमपि तत् पुरं प्राप्तः, वर्धमानपुरं प्राप्तः। गुप्तधनगृहं पृच्छन्, इत्युक्ते कुत्र अस्ति अड्रेस्, तत् पृच्छन् कृच्छ्रात्, इत्युक्ते अतिकष्टात् कृच्छ्रात् लब्ध्वा प्राप्य, तत् स्थानं प्राप्य, तत् गृहं गुप्तधनं गृहं प्राप्य अस्तमितसूर्ये, यदा सूर्यास्तमसमयः भवति, सूर्ये अस्तमिते तस्मिन् समये प्रविष्टः। कुत्र प्रविष्टः, गुप्तधनं गृहं प्रविष्टः। अथ एषः भार्यापुत्रसमेतेन, एषः गुप्तधनः भार्यापुत्रसमेतः भवति। इदानीम् एतेन गुप्तधनेन एषः
सोमिलकः निर्भर्त्स्यमानः हठात् गृहं प्रविश्य उपविष्टः। यद्यपि निर्भर्त्स्यमानः इत्युक्ते तत्र कश्चित् जनः आगच्छति चेत् परुषवचनं वदति, इत्युक्ते किमपि वदति किल, बहु परुषं वक्तुं शक्नुमः किल। तथापि हठात् इत्युक्ते बलात् किञ्चित् कष्टेन प्रविश्य उपविष्टः गृहे। पूर्वकाले अतिथिसत्कारम् इत्यपि सर्वम् आसीत् पूर्वकाले, तथापि ते आगच्छन्ति, यत्र बहु प्रयाणं कुर्वन्ति तथापि ते आगच्छन्ति पूर्वकाले, भारते विशिष्य। ततश्च भोजनवेलायां तस्यापि कुटुम्बं किं करोति, भक्तिवर्जितं किञ्चित् भोजनम्, अशनम् इत्युक्ते किञ्चित् भोजनं दत्तं। परन्तु कथम्, अतिथिसत्कारेण दत्तं वा? अतिथिसत्कारं किमपि न भवति, भक्तिवर्जितं भवति, भक्ति किमपि भवति, आदरण किमपि न भवति। तत्र भोजनवेलायां तस्यापि किञ्चित् दत्तं भवति। ततश्च भुक्त्वा तत्रैव यावत् सुप्तः, रात्रौ, निशीथे इत्युक्ते रात्रौ, पश्यति, तावत् तौ अपि द्वौ पुरुषौ परस्परं मन्त्रयतः। तत् बहु सम्यक् अस्ति। इदानीं समयः अतीतः अस्ति। मन्त्रयतः, तत्र एकः वदति, भोः कर्तः, कर्माधिष्ठानदेवता वदति, भोः कर्तः, किं त्वया अस्य गुप्तधनस्य अन्यः अधिकः व्ययः निर्मितः? So they have a limit on how much this guy can spend. So that is a process that we don't know, that is beyond us. किमर्थं गुप्तधनस्य अन्यः अधिकः व्ययः निर्मितः? इदानीम् अत्र भोजनं दत्तं किल, व्ययः आसीत् तत्। यत् सोमिलकस्य अनेन भोजनं दत्तं, तस्य व्ययम् अभवत् किल। कथमेतत् इति पृष्टवान्। तद् अयुक्तं त्वया कृतम् इति इदानीं निन्दां करोति, उपालम्बः। तद् अयुक्तं त्वया कृतम्। इदानीं कर्तृ अधिष्ठानदेवता वदति, भोः कर्मन् न मम अत्र दोषः, मया पुरुषस्य लाभप्राप्तिः दातव्या, तत् परिणतिः पुनः त्वत् आयत्ता, your responsibility, whether it is up or down, द व्ययः इति वदति। अथ असौ यावत् उत्तिष्ठति तावत् गुप्तधनः विसूचिकया, कलरा फीवर्, विसूचिकया खिद्यमानः, रुजा इत्युक्ते रुजाभिभूतः इत्युक्ते रोगेण परितप्तः क्षणं तिष्ठति। त्वतः द्वितीय अन्नी तद्दोषेण कृत उपवासः संजातः. So that minus whatever vyayah is done here, he subtracts that on the next day. Due to his illness, he was not able to eat. And सोमिलकः अपि प्रभाते तद्गृहात् निष्क्रम्य उपभुक्तधनगृहं गतः। इदानीम् अस्तु, अग्रिम पुनः वक्ष्यामि तत्। किञ्चित् अशनं दत्तं, ततश्च भुक्त्वा तत्रैव यावत् सुप्तः रात्रौ पश्यति, तावत् तौ अपि द्वौ पुरुषौ परस्परं मन्त्रयतः। तत्र एकः भोः कर्तः, किं त्वया अस्य गुप्तधनस्य अन्यः अधिकः व्ययः निर्मितः? यत् सोमिलकस्य अनेन भोजनं दत्तं तद् अयुक्तं त्वया कृतम्। इदानीं कर्तृधिष्ठानदेवताः, भोः कर्मन् न मम अत्र दोषः, मया पुरुषस्य लाभप्राप्तिः दातव्या,
लाभप्राप्तिः दातव्या। तत् परिणतिः पुनः त्वत् आयत्ता। मया यत् कृतं तत् सम्यक् एव। अत असौ एषः यावदुत्तिष्ठति तावत् गुप्तधनः विसूचके। यावदुत्तिष्ठति इत्युक्ते सोमिलकः निद्रायाः पुनः उत्तिष्ठति तावत् गुप्तधनः विसूचिकया खिद्यमानः रुजाभिभूतः क्षणं तिष्ठति। ततः द्वितीयदिने तद्दोषेण कृतोपवासः सञ्जातः। मङ्गलेन। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। हरि ओम, नमो नमः। धन्यवाद। धन्यवाद। धन्यवाद।